नमस्कार, संस्कृत भाषा शिक्षण में आप सभी का हार्दिक स्वागत है। पूर्व पाठों में हमने कर्तरी, कर्मणि और भावे प्रयोग कैसे होते हैं यह जान लिया। अब एक नए विषय के बारे में जानकारी प्राप्त करेंगे। नमो नमः। नमो नमः। स्वागतम सर्वेभ्यः। पूर्वतनेषु बहुषु पाठेषु वयं कर्तरि कर्मणि भावे प्रयोगाणां विषये ज्ञानं प्राप्नुवन्तः आस्म। प्रयोगाः इति कश्चन महान् प्रपञ्चः। तत्र ज्ञातव्याः अंशाः बहवः सन्ति। विभिन्नेषु लकारेषु प्रयोगाः कथं करणीयाः इति वयं ज्ञातवन्तः। अद्य अन्यम् एकं नूतनम् अंशं जानीमः। अहं किं लिखितवान् पठन्तु। समीचीनं। गतवान्, पठितवान्, पीतवान्, स्थितवान्, दृष्टवान् इत्यादीनि सर्वाणि अपि तवतु प्रत्ययान्तानि रूपाणि। कानि रूपाणि? तवतु प्रत्ययान्तानि रूपाणि। समीचीनम्। एतेषां प्रयोगः सर्वदापि कर्तरि एव क्रियते। तवतु प्रत्ययान्तानां प्रयोगः कर्तरि एव क्रियते। एतानि तु रूपाणि पुल्लिङ्गे। एतेषां स्त्रीलिङ्गे रूपाणि अपि भवन्तः जानन्ति एव। यथा गतवान् इत्यस्य गतवती किं भवति? गतवती। पठितवान् इत्यस्य पठितवती। पीतवान् इत्यस्य पीतवती। स्त्रीलिङ्गे तादृशानि रूपाणि भवन्ति। एतावत् भवन्तः जानन्ति एव। तथापि वाक्येषु एतेषां प्रयोगः कथं कृतः आसीत् इति स्मरणार्थं पुनः एकवारं सर्वेपि एकम् एकं वाक्यं वदन्तु। भवान् आरम्भं करोतु। गौरीशः द्वारम् उद्घाटितवान्। अहं सुन्दरं पुष्पं दृष्टवान्। सः देवालयं प्रति गतवान्। चालकः विमानं चालितवान्। सः जलं पीतवान्। सः पत्रिकां पठितवान्। सर्वेषु वाक्येषु सः सः इत्येव वक्तव्यमिति नास्ति। अन्यदपि वदतु। भवती वदतु। अम्बा पाकं कृतवती। समीचीनं। शिक्षकः पाठं पाठितवान्। कविः पद्यं लिखितवान्। शीला नूतनवस्त्रं धृतवती। अध्यक्षः वेदिकायां स्थितवान्। मोहनः समुद्रतीरे क्रीडितवान्। समीचीनं। सर्वे उत्तमानि वाक्यानि उक्तवन्तः। भवन्तः सर्वे अस्य प्रयोगं ज्ञातवन्तः। उक्तवन्तः, ज्ञातवन्तः इत्यादीनि रूपाणि बहुवचनरूपाणि। एतद् भवन्तः सम्यक् ज्ञातवन्तः। स्मरणीयः अंशः एषः अस्ति। क्तवतु प्रत्ययान्तस्य प्रयोगः सर्वदापि कर्तरि एव। तर्हि कर्मणि प्रयोगः यदा क्रियते कथम् एतस्य परिवर्तनं भवति इति इदानीं जानीमः। कर्तरि भूतकाले यथा क्तवतु प्रत्ययान्तस्य प्रयोगः क्रियते तथैव कर्मणि भावे च भूतकाले
क्त प्रत्ययान्तस्य उपयोगः क्रियते। कस्य उपयोगः क्रियते? प्रत्ययान्तस्य प्रयोगः क्रियते। समीचीनम्। अस्य रूपाणि कथं भवन्ति इति चेत् अत्यन्तं सुलभानि रूपाणि एतानि। यथा गतवान् इत्यस्ति, गतम् इति रूपम्। पठितवान् इत्यस्ति, तस्य रूपं भवति पठितम्। पीतवान् इत्यस्ति, अस्य रूपं भवति किं भवति? पीतम्। गतं, पठितं, पीतं, दृष्टं, श्रुतं, कृतं, स्थितं इत्यादीनि रूपाणि भवन्ति कर्मणि भावे च भूतकाले। स्पष्टमभवत्? आम्, स्पष्टम् अभवत्। समीचीनं। तर्हि एतेषां प्रयोगपरिवर्तनं कथं करणीयम् इति इदानीं जानीमः। कानिचित् वाक्यानि लिखामि, परिशीलयन्तु। रामः गतवान्। नम्रता पठितवती। शिशुः रुदितवान्। अत्र गतवान्, पठितवती, रुदितवान् इत्यत्र कः प्रत्ययः अस्ति? प्रत्ययः अस्ति, क्तवतु प्रत्ययः अस्ति। समीचीनं। यदा प्रयोगपरिवर्तनं क्रियते अस्मिन् स्थाने क्त प्रत्ययान्तस्य रूपम् उपयोक्तव्यं। तदा भवन्तः जानन्ति अत्र कर्तृपदस्य प्रथमविभक्तिः अस्ति। कर्मणि प्रयोगे कर्तृपदस्य का विभक्तिः भवति? तृतीया विभक्तिः भवति। समीचीनम्। अतः तदा वाक्यम् एवं भवति, रामेण गतम्। किं वाक्यम्? रामेण गतम्। द्वितीयं वाक्यं किं भवति? भवन्तः एव वदन्तु। नम्रतया पठितम्। बहु समीचीनम्। नम्रतया पठितम्। तृतीयं वाक्यं कः वदति? विश्वनाथ, भवान् वदतु। शिशुना रुदितम्। बहु समीचीनं। शिशुना रुदितम्। शिशुना रुदितम्। अतः गतं, पठितं, रुदितम् इत्यादि रूपाणि क्त प्रत्ययान्तानि रूपाणि। वस्तुतः रूपज्ञाने बहु सौलभ्यमस्ति। क्तवतु प्रत्ययान्तं रूपं यदस्ति तत्रैव कश्चन भागः। गतं, पठितं, रुदितम् एतेन प्रकारेण रूपाणि भवन्ति। इदानीम् अहं कानिचित् वाक्यानि वदामि यत्र क्तवतु प्रत्ययान्तस्य प्रयोगः कृतः भवति। भवन्तः क्तान्तानां प्रयोगं कृत्वा वाक्यपरिवर्तनं कृत्वा वदन्तु। यथा चोरः चोरितवान्। चोरेण चोरितम्। गुरुः पाठितवान्। गुरुणा पाठितम्। अम्बा कृतवती। अम्बया कृतम्। बालकः हसितवान्। बालकेन हसितम्। भगिनी लज्जितवती। भगिन्या लज्जितम्। सेवकः नीतवान्। सेवकेन
नीतम् गोविन्दः खादितवान् गोविन्देन खादितम् सीता पीतवती सीतया पीतम् अहं दृष्टवान् मया दृष्टम् त्वं हसितवान् त्वया हसितम् समीचीनं सम्यक् प्रयोग परिवर्तनं भवन्तः कृतवन्तः गतम, पीतम, लिखितम आदि त प्रत्यय रूप है। इनका वाक्यों में कैसे प्रयोग करना है ये भी आपने जान लिया। परन्तु अत्र स्मरणीयः कश्चन अंशः अस्ति। कः सः इत्युक्ते रामेण गतं नम्रतया पठितम् अनयोः वाक्ययोः मध्ये कर्मपदम् अस्ति किम्? नास्ति सत्यं कर्मपदं नास्ति। यत्र कर्मपदं नास्ति तत्र अस्माभिः चिन्तनीयं नास्ति। गतवान् इति स्थाने गतम् इति उपयोक्तुं शक्नुमः एव। किन्तु यदि मध्ये कर्मपदम् अस्ति तर्हि किञ्चित् परिवर्तनं भवति। तद् कथमिति पश्यामः। एतानि वाक्यानि पठामि। अरविन्दः विद्यालयं गतवान्। मीना मंदिरं गतवती। लक्ष्मणः पर्णशालां गतवान्। सर्वत्रापि क्तवतु प्रत्ययान्तं रूपम् अस्ति न वा? प्रयोग परिवर्तनं यदा कुर्मः क्त प्रत्ययान्तं रूपं प्रयोक्तव्यं। तदा अत्र किं भवति? सर्वेषां स्थाने गत इति परिवर्तनं भवति। वयं जानीमः न वा? पूर्वं यानि वाक्यानि उक्तवन्तः तेषु सर्वेषु गतं, पठितं, लिखितं इति नपुंसकलिङ्गरूपाणि प्रयुक्तवन्तः। यतः तत्र पूर्वं कर्म न आसीत्। एतेषु वाक्येषु मध्ये कर्म अस्ति। यदा प्रयोग परिवर्तनं कुर्मः कर्मणः प्रथमा विभक्तिः भवति। का विभक्तिः भवति? प्रथमा विभक्तिः भवति। अतः अत्र अरविन्देन विद्यालयः इति भवति। अतः यतः विद्यालयः इति उच्यते अतः अस्माभिः अग्रे गतः इति प्रयोगः करणीयः। अरविन्देन विद्यालयः गतः इति प्रयोगः करणीयः। एवमेव अत्र मन्दिरम् इत्यस्ति। मीना मन्दिरं गतवती। मन्दिरम् इति नपुंसकलिङ्गः शब्दः अस्ति। अतः अस्य प्रयोग परिवर्तनावसरे किं वाक्यं वक्तव्यं वदन्तु? मीनया मन्दिरं गतम्। मीनया मन्दिरं गतम्। किमर्थं गतम् इति वक्तव्यं? नपुंसकलिङ्गः। मन्दिरम् इति नपुंसकलिङ्गशब्दः अस्ति। अतः गतम् इति वक्तव्यम्। अस्मिन् वाक्ये लक्ष्मणः पर्णशालां गतवान्। पर्णशाला इति स्त्रीलिङ्गशब्दः अस्ति। अतः अत्रापि गतशब्दोऽपि स्त्रीलिङ्गे प्रयोक्तव्यः। अतः किं वाक्यं वक्तव्यं भवति? लक्ष्मणेन पर्णशाला गता। लक्ष्मणेन पर्णशाला गता इति वाक्यं वक्तव्यं भवति। अतः अस्माभिः जागरूकैः भवितव्यम्।
यदा कर्मणि प्रयोगः क्रियते तदा कर्मपदस्य यत् लिङ्गम् अस्ति तदेव लिङ्गं क्तप्रत्ययान्तस्यापि भवति। एषः अंशः स्मरणीयः। एवमेव वचनविषयेपि अनुसरणम् अस्ति एव। त प्रत्यय जब कर्मणि में प्रयोग किया जाता है तब वह कर्म पद का लिंग और वचनों का अनुसरण करता है। एतम् अंशं मनसि निधाय इदानीम् अग्रे एकम् अभ्यासं कुर्मः। अत्र कानिचित् वाक्यानि सन्ति। एतेषु सर्वेषु क्तवतु प्रत्ययस्य प्रयोगः कृतः अस्ति। क्तान्तस्य उपयोगं कृत्वा कर्मणि भावे वा वाक्यं वक्तव्यं। पुरुषः कार्यं कृतवान्, पुरुषेण कार्यं कृतम्, एतेन प्रकारेण वक्तव्यं। वदन्तु, पुरुषः कार्यं कृतवान्। पुरुषेण कार्यं कृतम्। कविः कवितां लिखितवान्। कविना कविता लिखिता। गोविन्दः ग्रामं गतवान्। गोविन्देन ग्रामः गतः। महिला शाटिकां धृतवती। महिलया शाटिका धृता। यान्त्रिकः यन्त्रं निर्मितवान्। यान्त्रिकेन यन्त्रं निर्मितम्। राजीवः मिष्टान्नं खादितवान्। राजीवेन मिष्टान्नं खादितम्। रामः रावणं हतवान्। रामेण रावणः हतः। रावणः सीताम् अपहृतवान्। रावणेन सीता अपहृता। अहं जर्मन् भाषां विस्मृतवान्। मया जर्मन् भाषा विस्मृता। अलसः उपायान् चिन्तितवान्। अलसेन उपायाः चिन्तिताः। देवः भक्तान् रक्षितवान्। देवेन भक्ताः रक्षिताः। धीवरः जालं प्रसारितवान्। धीवरेण जालं प्रसारितम्। बहु समीचीनं। यदि कर्मपदं भवति तर्हि तस्य लिङ्गम् अनुसृत्य कथं प्रयोगः करणीयः इति विषये भवन्तः कुशलाः जाताः। मुझे विश्वास है कि आप त प्रत्यय के प्रयोग से परिचित हैं। इस बारे में और भी अभ्यास अगले पाठ में हम करेंगे। अनित्यानि शरीराणि विभवो नैव शाश्वतः। अनित्यानि शरीराणि विभवो नैव शाश्वतः। नित्यं सन्निहितो मृत्युः। नित्यं सन्निहितो मृत्युः। कर्तव्यो धर्मसंग्रहः। अनित्यानि शरीराणि विभवो नैव शाश्वतः। नित्यं सन्निहितो मृत्युः। कर्तव्यो धर्मसंग्रहः। कर्तव्यो धर्मसंग्रहः। अस्मिन् सुभाषिते सुभाषितकारः
मनुष्याणाम् अस्माकं कर्तव्यं किमिति बोधयति। सः वदति अनित्यानि शरीराणि, अस्माकं शरीराणि यानि सन्ति एतानि न शाश्वतानि, विभवो नैव शाश्वतः। संपत् लक्ष्मीः अस्ति चेदपि सा अपि अशाश्वता एव। नित्यं सन्निहितो मृत्युः, अन्यच्च मृत्युः प्रतिदिनम् अस्माकं समीपम् आगच्छति। एवं स्थितौ अस्माभिः किं करणीयम् इति चेत् कर्तव्यो धर्मसङ्ग्रहः। अस्माभिः एतद् स्मरद्भिः धर्माचरणं करणीयम् इति। सुभाषित का अर्थ, हमारा शरीर अनित्य है, संपत्ति भी शाश्वत नहीं है, हर दिन मृत्यु हमारे समीप आती रहती है, इसलिए हमें वह काम करना चाहिए जिससे धर्म का संग्रह होता है। विनोबा भावे महोदयस्य नाम वयं सर्वेपि श्रुतवन्तः एव। भूदान यज्ञस्य प्रवर्तयिता सः कस्मिंश्चित् आश्रमे निवसति स्म। आश्रमं परितः केचन कृषिकाः वासं कुर्वन्ति स्म। कृषिकाणां क्षेत्राणि आसन्, क्षेत्रेषु आम्रवृक्षाः आसन्। तस्मिन् वर्षे आम्रवृक्षेषु फलोद्गमः उत्तमः आसीत्। वृक्षेषु पक्वाः आम्रशलाटवः विराजन्ते स्म। कृषिकाः अपि अत्यन्तं सन्तुष्टाः आसन्। परन्तु कस्मिंश्चित् दिने अकस्मात् झञ्झावातः आगतः। सर्वेपि आम्रशलाटवः पतिताः अभवन्। केचन शलाटवः भग्नाः अपि अभवन्। कृषिकाः अत्यन्तं दुःखिताः अभवन्। कृषिकाः पतितान् आम्रशलाटून् सङ्गृहीतवन्तः। तत्र उत्तमान् कण्डोले स्थापयित्वा विक्रयणार्थं समीपग्रामं गतवन्तः। कश्चन कृषिकः तम् आश्रममपि आगतवान्। यदा सः आश्रमम् आगतवान् तदा आश्रमवासिनः ज्ञातवन्तः यत् कृषिकः न्यूनमूल्येनापि आम्रशलाटूनां विक्रयणं कुर्यात् इदानीम् इति। अतः ते पृष्टवन्तः कण्डोलमितानां शलाटूनां किं मूल्यम् इति। कृषिकः उक्तवान् 3 रूप्यकाणि इति। परन्तु आश्रमवासिनः उक्तवन्तः नहि नहि, केवलं 1 रूप्यकं दद्मः, ददातु इति। तदा कृषिकः दुःखेन स्वदुरवस्थां निवेदितवान्। कृपया साहाय्यं कुर्वन्तु इति प्रार्थितवान्। अन्ततो गत्वा आश्रमवासिनः 1.5 रूप्यकं दत्वा कण्डोलमितान् शलाटून् क्रीतवन्तः। कृषिकः यदा ततः प्रतिनिवर्तमानः आसीत् तदा विनोबा महोदयः पृष्टवान्, तेषाम् आम्राणां वास्तविकं मूल्यं किम् इति। 3 रूप्यकाणि इति कृषिकः उक्तवान्। झटिति विनोबा महोदयः स्वहस्ततः 1.5 रूप्यकं तस्मै दत्वा तं प्रेषितवान्। ततः सः आश्रमवासिनः आहूय उक्तवान्, झञ्झावातकारणतः आम्राणि नष्टानि, तेन प्राप्यमाणोऽपि आयः नष्टः इति सः कृषिकः पूर्वमेव कष्टम् अनुभवन्नस्ति, दुःखम् अनुभवन्नस्ति। अस्यां स्थितौ तादृशस्य पीडा न उचिता, भवद्भिः अन्यायम् आचरितम् इति। आश्रमवासिनः सर्वेपि विनोबा महोदयस्य वाक्यं श्रुत्वा स्वीयं दोषं ज्ञातवन्तः। कथायाः अर्थः ज्ञातः वा? आम्, ज्ञातः। धन्यवादः। नमो नमः। नमो नमः। इसी के साथ ये पाठ यही समाप्त होता है। अगले पाठ में हम फिर मिलेंगे, तब तक के लिए धन्यवाद।